महोदय मया क्रमः उक्तः अस्ति सः क्रमः भवेत् महोदय भवान् किञ्चित् पश्यतु अपि भगिनी भवती पश्यतु शुभ सायंकालः भूतकालं पाठय शुभ सायंकालः वयं सर्वे वर्तमानकालं जानीमः वर्तमानकालं पठितवन्तः समीचीनं तर्हि अद्य वयं भूतकालस्य प्रयोगं पठिष्यामः तर्हि बालकः पठति बालकौ पठतः बालकाः पठन्ति त्वं पठसि आवां पठतः युवां पठतः यूयं पठत अहं पठामि आवां पठावः वयं पठामः इति वयं सर्वे जानीमः स्पष्टं तर्हि कृपया सोनं भगिनी आगच्छतु कृपया शब्द वर्णः बहु समीचीनं विसर्ग तम आव धन्यवादः समीचीनं तर्हि तु एते भूतकालस्य क्रिया प्रत्ययानि सन्ति तर्हि यदि वयं पठ धातु स्वीकृत्य पठति पठतः पठन्ति इति वर्तमानकाले भविष्यति तर्हि यदि वयं पठ प्लस त पठत इत्यस्य अग्रे अ स्थापयतु तर्हि अ प्लस पठ प्लस त किम् अभवत् अपठत् पठत् लिख शब्दस्य अ प्लस लिख प्लस त अर्थात अलिखत खाद खादत तर्हि पठतु अपठत अपठताम अपठन खाद धातु अखादताम अखादतन खादन पीब धातु अपीबत अपीबदाम अपीबान पीबान पीबन वद धातु अवदत अवदताम अवदन धातु हमेशा अर्धो રહેશે હા પઠ पठ धातु अपठत अपठताम अपठन क्रीड धातु अक्रीडत अक्रीडताम अक्रीडन गच्छ अगच्छत अगच्छताम अगच्छन चल धातु अचलत अचलताम अचलन किम् एतत् स्पष्टमस्ति वा न आम् कृपया उत्तिष्ठतु कृपया गच्छतु युवकः गच्छति युवकः किं करोति युवकः गच्छति युवकः अगच्छत् युवकः अगच्छत् कृपया आगच्छतु युवकः आगच्छति युवकः आगच्छति कृपया उत्तिष्ठतु युवकः आगच्छत् युवकः अगच्छत् युवकः आगच्छत् यदि द्वौ युवकौ तर्हि युवकौ गच्छताम् युवकाः अगच्छन्
युवकः अगच्छत्, युवकौ अगच्छताम्, युवकाः अगच्छन्। लिख धातु प्रयोगं करोतु। अलिखत्, अलिखताम्, अलिखन्। कृपया वाक्य प्रयोगं करोतु। कवि, कविः, कविः अलिखत्, कविः कविता अलिखत्, कविः, कविः अलिखत्, कवि अलिखताम्, कवयः अलिखन्। बहु समीचीनं। कृपया एकं वाक्यं वदतु। एक वाक्यस्य शब्दस्य प्रयोगं कृत्वा। पिता अगच्छत्, पितरौ अगच्छताम्, पितरः अगच्छन्। बहु समीचीनं। तर्हि एकं धातु, अपरः धातु हस। हस धातुः कः अभवत्? आहसत्, अहसत्, अहसताम्, अहसन्। अहसन्। बहु समीचीनम्। एकं वाक्यं प्रयोगं करोतु। विदूषकः अहसत्, अहसत्, विदूषकौ अहसताम्, विदूषकाः अहसन्। कृपया एकं वाक्यस्य प्रयोगं करोतु। कविः अवदत्, अवदत्, कवि अवदताम्, अवदताम्। कवयः अवदन्। बहु समीचीनं। विराटः अक्रीडत्, विराटौ अक्रीडताम्, विराटाः अक्रीडन्। बहु समीचीनं। विराटः बहु समीचीनम् अक्रीडन्। यानी मध्यम पुरुष। तर्हि युवकः अखादत्, अहं प्रातः काले अखादम्, अहम् अखादम्। किन्तु चलतु। कदाचित् वर्तमानकालस्य आधारेण अपि भवान् वक्तुं शक्नोति। अहं खादामि। वर्तमानकाल अहं खादामि, अहम् अखादम्। इति अधिकं स्पष्टं भवति। अहं प्रातः काले अहम् किन्तु तस्मात् पूर्वं वाक्यप्रयोगं हाँ, हाँ, पठम् अपठाव असा तो मध्यम पुरुषार्थ पछि उत्तम पुरुषार्थ आपण कन्फ्युजन मध्यम पक्षे उत्तम। हाँ। तर्हि एते तु अन्यपुरुषः अस्ति, अनन्तरं मध्यपुरुष, अनन्तरं उत्तमपुरुष। तर्हि मध्यमपुरुषे किं किं भवति? पठ धातु प्रयोगं करोतु। अपठः, अपठतम्, अपठत। कृपया लिख धातु प्रयोगं करोतु। अलिखः, अलिखतम्, अलिखन्। बहु समीचीनं। कृपया अलिखत, अलिखत। हस धातु प्रयोगं करोतु। अहसः, अहसताम्, अहसत। बहु समीचीनं। पत धातु प्रयोगं करोतु। अपतः, अपततम्, अपतत। चल धातु। अचलतः, अचलः, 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 अचलतम्, अचलत। सर्वे मिलित्वा वदतु। वद धातु। अवदः, अवदत्, अवदतम्, अवदत। क्रीड धातु। अवदम्, अक्रीडः, अक्रीडतम्, अक्रीडत। गच्छ धातु। अगच्छः, अगच्छतम्, अगच्छत। बालकः त्वम्। अगच्छः, अगच्छतम्, अगच्छत। त्वम् अगच्छः, युवाम् अगच्छताम्, अगच्छतम्, यूयम् अगच्छत। समीचीनं। लिख धातु। त्वम् अलिखः, युवाम् अलिखतम्, यूयम् अलिखत। किम् एतत् स्पष्टमस्ति वा न? कृपया एकमपि वाक्यं वदतु। कोऽपि वाक्यस्य शब्दस्य प्रयोगं योजयित्वा। मध्यमपुरुष। त्वम् अपठः, युवाम् अपठतम्, यूयम् अपठत। बहु समीचीनं। सोनं भगिनी एकस्य त्वं अचलः, अचलः, युवाम् अचलतम्, तं। यूयम् अचलत। बहु समीचीनं। नृणाल महोदय। त्वम् अपतः, अपतः, युवाम् अपततम्, यूयम् अपतत। बहु समीचीनं। भवान् त्वम् अपठः, युवाम् अपठतम्, यूयम् अपठत। किम् एतत् समीचीनं? तर्हि उत्तमपुरुषे यदि पठ धातुं स्वीकृत्य वयं वदामः तर्हि अपठम्, अपठाव,
अपठा म हस धातु अहसम अहसाव अहसाम तर्हि वद धातु स्वीकृत्य करोतु क्रियापदम् अवदम् वदाव बहुवचने नुरान् बहुवचने क्रीड धातु प्रयोगं करोतु अक्रीडाम अक्रीडाव अक्रीडाम बहु समीचीनं भगवत् महोदय अक्रीडम अक्रीडाव अक्रीडाम गच्छ धातु प्रयोगं करोतु अहम अगच्छम गच्छम अगच्छम अगच्छम अगच्छाव अगच्छाम बहु समीचीनं सोनम भगिनी कृपया हस धातु प्रयोगं करोतु अहसम अहसाव अहसाम बहु समीचीनं शिशुः अहम अहम अहसम आवाम अहसाव वयम अहसाम समीचीनम् अहम अहम अक्रीडाम क्रीडम अहम अक्रीडम आवाम अक्रीडाव वयम अक्रीडाम अहम अहम अचलम आवाम अचलाव वयम अचलाम समीचीनं स्पष्टमस्ति वा न कापि समस्या नास्ति तर्हि मृणाल महोदय एकं वाक्यं प्रयोगं करोतु अहम अवदाम बहु समीचीनम् अवदम अहम अवदम आवाम अवदाव अवदाव वयम अवदाम बहु समीचीनं कृपया अहम अखादम आवाम अखादाव बहु समीचीनं वयम अखादाम बहु समीचीनं अहम अलिखम आवाम अलिखाव वयम अलिखाव बहु समीचीनं अहम अपठम आवाम अपठाव वयम अपठाम किम् एतत् स्पष्टमस्ति वा तर्हि वयं यदि गच्छ धातोः प्रयोगं करोतु तर्हि त्रिषु गम धातु गम अस्ति गम चिन्ता नास्ति गम धातु तर्हि त्रिषु पुरुषेषु त्रिषु पुरुषेषु पुरुषेषु त्रिषु पुरुषेषु किम् अभवत् गम धातु अगच्छत् अगच्छताम अगच्छन् अगच्छत अगच्छतम अगच्छत अगच्छाम अगच्छाव अगच्छाम लिख धातु अलिखत अलिखताम अलिखन् अलिखः अलिखतम अलिखत अलिखम अलिखाव अलिखाव अलिखाम किम् एतत् स्पष्टमस्ति कृपया कोऽपि नववाक्यानि वक्तुं शक्नोति वा न कृपया शिक्षकः अपठः शिक्षकौ अपठताम् शिक्षकः अपठत् त्वम् अपठः त्वाम् अपठतम् तुल्यम् अपठत अहम् अपठम् आवाम् अपठाव वयम् अपठाम बहु समीचीनं भवान् वक्तुं कालिदासः अलिखत् कृपया कोऽपि स्त्रीलिङ्गे वा कालिदासः अलिखत् भारवी कालिदासौ अलिखताम् भारवी कालिदास माघाः अलिखन् समीचीनम् अलिखः युवाम् अलिखतम् यूयम् अलिखत अहम् अलिखम् आवाम् अलिखाव वयम् अलिखाम भवति साधुः बहु समीचीनं साधु अगच्छत् साधु अगच्छताम् साधवः अगच्छन् त्वम् अगच्छः युवाम् अगच्छतम् यूयम् अगच्छत अहम् अगच्छम् आवाम् अगच्छाव वयम् अगच्छाम स्पष्टमस्ति वा धन्यवादः बोलो प्रतिभगिनी वसुधा जी सजेशन भवान् सम्यक् पाठितवान् क्रमः अपि सम्यक् आसीत् आत्मविश्वासः समीचीनमासीत् भाषणमपि भवान् उक्तवान् परन्तु TLM आवश्यकता TLM आवश्यकता भवति तर्हि बहु समीचीनं पाठितवान् धन्यवादः यदि इदं लिखितुं न शक्नोति तर्हि स्वयं कम्प्यूटरैस् लिखित्वा अपि आनेतुं शक्नोति समयः नास्ति कोऽपि भवतः स्पष्टता अभवत्
भवतः कथं पाठनीयं तर्हि अहं ताम् आनीतवान्। हाँ तदपि समीचीनं सर्वे तु न आगमितुं सर्वत्र अतः एकं कालं पाठयामः सर्वे कालाः अनेन प्रकारेण एव पाठ्यन्ते स्पष्टता इतोपि भवान् किञ्चित् तत्र विवरणं पठ प्रस्थ बराबर पठ अग्रे अयोजयामः अपठ इति वक्तुं शक्नोति इति भवान् उक्तवान् किन्तु इतोपि स्पष्टं कर्तुं समीचीनं चलो चलो महोदय तो स्वच्छं करोतु कृपया।